श्रीबगलाष्टोत्तरशतनाम स्तोत्रम्। ध्यानम्। सौवर्णासनसंस्थितां त्रिनयनां पीतां शुकोल्लासिनीं हेमाभाङ्गरुचिं शशाङ्कमुकुटां सच्चम्पकस्रक्युतां हस्तैरमुत्करपाशवज्ररसनाः सम्बिभ्रतीं भूषणैः व्याप्ताङ्गीं बगलामुखीं त्रिजगतां संस्तम्भिनीं चिन्तये। विनियोग। ॐ अस्य श्रीपीताम्बर्यष्टोत्तरशतनामस्तोत्रस्य सदाशिवऋषि अनुष्टुप् छन्दः, श्रीपीताम्बरी देवता, श्रीपीताम्बरी प्रीतये जपे विनियोगः। नारद उवाच। भगवन् देव देवेश सृष्टिस्थितिलयात्मक शतमष्टोत्तरं नाम्ना बगलाया बदाधुना। श्रीभगवानुवाच। शृणु वत्स प्रवक्ष्यामि नाम्नाष्टोत्तरं शतं पीताम्बर्या महादेव्या स्तोत्रं पापप्रणाशनं यस्य प्रपठनात् सद्यो वादिमूको भवेत् क्षणात्। रिपूणां स्तम्भनं याति सत्यं सत्यं वदाम्यहम्। स्तोत्रम्। ॐ बगला विष्णुवनिता विष्णुशङ्करभामिनी बहुला वेदमाता च महाविष्णुप्रसूरपि महामत्स्या महाकूर्मा महावाराहरूपिणी नरसिंहप्रिया रम्या वामना वटुरूपिणी जामदग्न्यस्वरूपा च रामा रामप्रपूजिता कृष्णा कपर्दिनी कृत्या कलहाकलकारिणी बुद्धिरूपा बुद्धभार्या बौद्धपाखण्डखण्डिनी कल्किरूपा कलिहरा कलिदुर्गतिनाशिनी कोटिसूर्यप्रतीकाशा कोटिकन्दर्पमोहिनी केवला कठिना काली कला कैवल्यदायिनी केशवी केशवाराध्या किशोरी केशवस्तुता रुद्ररूपा रुद्रमूर्ति रुद्राणी रुद्रदेवता नक्षत्ररूपा नक्षत्रा नक्षत्रेश प्रपूजिता नक्षत्रेश प्रिया नित्या नक्षत्रपतिवन्दिता नागिनी नागजननी नागराजप्रवन्दिता नागेश्वरी नागकन्या नागरी च नगात्मजा नगाधिराजतनया नगराजप्रपूजिता नवीननीरदा पीता श्यामा सौन्दर्यकारिणी रक्ता नीला घना शुभ्रा श्वेता सौभाग्यदायिनी सुन्दरी सौभगा सौम्या स्वर्णभास्वर्गतिप्रदा रिपुत्रासकरी रेखा शत्रुसंहारकारिणी भामिनी च तथा माया स्तम्भिनी मोहिनी शुभा रागद्वेषकरी रात्रि रौरवध्वंसकारिणी यक्षिणी सिद्धनिवहा सिद्धेशा सिद्धिरूपिणी लङ्कापतिध्वंसकरी लङ्केशरिपुवन्दिता लङ्कानाथकुलहरा महारावणहारिणी देवदानवसिद्धौघपूजिता परमेश्वरी पराणुरूपा परमा परतन्त्रविनाशिनी वरदा वरदाराध्या वरदानपरायणा वरदेशप्रिया वीरा वीरभूषणभूषिता वसुदा बहुदा वाणी ब्रह्मरूपा वरानना बलदा पीतवसना पीतभूषणभूषिता पीतपुष्पप्रिया पीतहारा पीतस्वरूपिणी इति ते कथितं विप्र नाम्नाष्टोत्तरं शतं यः पठेत् पाठ्येद्वापि शृणुयाद्वा समाहितः तस्य शत्रुः क्षयं सद्यो याति नैवात्र संशयः। प्रभातकाले प्रयतो मनुष्यः पठेत् सुभक्त्या परिचिन्त्य पीतां द्रुतं भवेत् तस्य समस्तवृद्धिर्विनाशमायाति च तस्य शत्रुः।